उपासते श्रद्धया परयोपेताः ये मे युक्तथमामताः ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम् सन् नियम इंद्रियग्रावम सर्वत्र समभुक्थयः ते प्राप्नुवन्ति मामेवा सर्वभूतहिते रताः प्रेसो स्थिततरस्य आहु्यर्था सद्ध चेतसाम् देह वद्धिनवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्फलाः अनन्येनैव योगेन मां ध्यायन्त उपासते संसारसागरात् भवामि न चिरात् पार्थ मय्यावेशित चेतसाम् मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अथ ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि महि स्थिरम् अभ्यासयोगेन ततो मामिष्ठाप्तुं अभ्यासेभ्य अभ्यासे समर्थासे मत्कर्म

्यागाश्चातिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमि तन्तु

उदासीनो गतव्यम्भ्यागे यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टे न शोचति न काङ्क्षति शुभा, शुभा परित्यागे क्तिमान्यस्य मे प्रियः समश्चत्रौ च मित्रे च तथामानावमानयोः शीतोष्णसुखदुःखेषु समः विभर्जितः तत्सत् इति श्रीमद्भगवद्भेदारुपनिषत्सु द्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम अथ द्वादशोऽध्यायः